श्री गुरुभ्यो नमः। श्री लक्ष्मी सहस्रनामावली। ॐ श्रीं नित्यगतायै नमः। ॐ श्रीं अनन्तनित्यायै नमः। ॐ श्रीं नन्दिन्यै नमः। ॐ श्रीं जनरञ्जन्यै नमः। ॐ श्रीं नित्यप्रकाशिन्यै नमः। ॐ श्रीं स्वप्रकाशस्वरूपिण्यै नमः। ॐ श्रीं महालक्ष्म्यै नमः। ॐ श्रीं महाकाल्यै नमः। ॐ श्रीं महाकन्यायै नमः। ॐ श्रीं सरस्वत्यै नमः। ॐ श्रीं भोगवैभवसन्धात्र्यै नमः। ॐ श्रीं भक्तानुग्रहकारिण्यै नमः। ॐ श्रीं ईशावास्यायै नमः। ॐ श्रीं महामायायै नमः। ॐ श्रीं महादेव्यै नमः। ॐ श्रीं महेश्वर्यै नमः। ॐ श्रीं हृल्लेखायै नमः। ॐ श्रीं परमायै नमः। ॐ श्रीं शक्तये नमः। ॐ श्रीं मातृकाबीजरूपिण्यै नमः। ॐ श्रीं नित्यानन्दायै नमः। ॐ श्रीं नित्यबोधायै नमः। ॐ श्रीं नादिन्यै नमः। ॐ श्रीं जनमोदिन्यै नमः। ॐ श्रीं सत्यव्रत्ययिन्यै नमः। ॐ श्रीं स्वप्रकाशात्मरूपिण्यै नमः। ॐ श्रीं त्रिपुरायै नमः। ॐ श्रीं भैरव्यै नमः। ॐ श्रीं विद्यायै नमः। ॐ श्रीं हंसायै नमः। ॐ श्रीं वागीश्वर्यै नमः। ॐ श्रीं शिवायै नमः। ॐ श्रीं वाग्देव्यै नमः। ॐ श्रीं महारात्र्यै नमः। ॐ श्रीं कालरात्र्यै नमः। ॐ श्रीं त्रिलोचनायै नमः। ॐ श्रीं भद्रकाल्यै नमः। ॐ श्रीं कराल्यै नमः। ॐ श्रीं महाकाल्यै नमः। ॐ श्रीं तिलोत्तमायै नमः। ॐ श्रीं काल्यै नमः। ॐ श्रीं कराळवक्त्रान्तायै नमः। ॐ श्रीं कामाक्षै नमः। ॐ श्रीं कामदायै नमः। ॐ श्रीं शुभायै नमः। ॐ श्रीं चण्डिकायै नमः। ॐ श्रीं चण्डरूपेशायै नमः। ॐ श्रीं चामुण्डायै नमः। ॐ श्रीं चक्रधारिण्यै नमः। ॐ श्रीं त्रैलोक्यजनन्यै नमः। ॐ श्रीं देव्यै नमः। ॐ श्रीं त्रैलोक्यविजयोत्तमायै नमः। ॐ श्रीं सिद्धलक्ष्म्यै नमः। ॐ श्रीं क्रियालक्ष्म्यै नमः। ॐ श्रीं मोक्षलक्ष्म्यै नमः। ॐ श्रीं प्रसादिन्यै नमः। ॐ श्रीं उमायै नमः। ॐ श्रीं भगवत्यै नमः। ॐ श्रीं दुर्गायै नमः। ॐ श्रीं चान्द्रै नमः। ॐ श्रीं दाक्षायण्यै नमः। ॐ श्रीं प्रत्यङ्गिरायै नमः। ॐ श्रीं धरायै नमः। ॐ श्रीं वेलायै नमः। ॐ श्रीं लोकमात्रे नमः। ॐ श्रीं हरिप्रियायै नमः। ॐ श्रीं पार्वत्यै नमः। ॐ श्रीं परमायै नमः। ॐ श्रीं देव्यै नमः। ॐ श्रीं ब्रह्मविद्याप्रदायिन्यै नमः। ॐ श्रीं अरूपायै नमः। ॐ श्रीं बहुरूपायै नमः। ॐ श्रीं विरूपायै नमः। ॐ श्रीं विश्वरूपिण्यै नमः। ॐ श्रीं पञ्चभूतात्मिकायै नमः। ॐ श्रीं परायै नमः। ॐ श्रीं काल्यै नमः। ॐ श्रीं मायै नमः। ॐ श्रीं पञ्चिकायै नमः। ॐ श्रीं वाङ्मय्यै नमः। ॐ श्रीं हविप्रत्यधिदेवतायै नमः। ॐ श्रीं देवमात्रे नमः। ॐ श्रीं सुरेशानायै नमः। ॐ श्रीं वेदगर्भायै नमः। ॐ श्रीं अम्बिकायै नमः। ॐ श्रीं धृत्यै नमः। ॐ श्रीं सङ्ख्यायै नमः। ॐ श्रीं जातये नमः। ॐ श्रीं क्रियाशक्त्यै नमः। ॐ श्रीं प्रकृत्यै नमः। ॐ श्रीं मोहिन्यै नमः। ॐ श्रीं मह्यै नमः। ॐ श्रीं यज्ञविद्यायै नमः। ॐ श्रीं महाविद्यायै नमः। ॐ श्रीं गुह्यविद्यायै नमः। ॐ श्रीं विभावर्यै नमः। ॐ श्रीं ज्योतिष्मत्यै नमः। ॐ श्रीं महामात्रे नमः। ॐ श्रीं सर्वमन्त्रफलप्रदायै नमः। ॐ श्रीं दारिद्र्यध्वंसिन्यै नमः। ॐ श्रीं देव्यै नमः। ॐ श्रीं हृदयग्रन्थिभेदिन्यै नमः। ॐ श्रीं सहस्रादित्यसङ्कासायै नमः। ॐ श्रीं चन्द्रिकायै नमः। ॐ श्रीं चन्द्ररूपिण्यै नमः। ॐ श्रीं गायत्र्यै नमः। ॐ श्रीं सोमसम्भूत्यै नमः। ॐ श्रीं सावित्र्यै नमः। ॐ श्रीं प्रणवात्मिकायै नमः। ॐ श्रीं शाङ्कर्यै नमः। ॐ श्रीं वैष्णव्यै नमः। ॐ श्रीं ब्राह्म्यै नमः। ॐ श्रीं सर्वदेवनमस्कृतायै नमः। ॐ श्रीं सेव्यदुर्गायै नमः। ॐ श्रीं कुबेराक्षै नमः। ॐ श्रीं करवीरनिवासिन्यै नमः। ॐ श्रीं जयायै नमः। ॐ श्रीं विजयायै नमः। ॐ श्रीं जयन्त्यै नमः। ॐ श्रीं अपराजितायै नमः। ॐ श्रीं कुब्जिकायै नमः। ॐ श्रीं कालिकायै नमः। ॐ श्रीं शास्त्र्यै नमः। ॐ श्रीं वीणापुस्तकधारिण्यै नमः। ॐ श्रीं सर्वज्ञशक्त्यै नमः। ॐ श्रीं श्रीशक्त्यै नमः। ॐ श्रीं ब्रह्मविष्णुशिवात्मिकायै नमः। ॐ श्रीं इडापिङ्गलिकामध्यमृणालीतन्तुरूपिण्यै नमः। ॐ श्रीं यज्ञेशान्त्यै नमः। ॐ श्रीं प्रधायै नमः। ॐ श्रीं दीक्षायै नमः। ॐ श्रीं दक्षिणायै नमः। ॐ श्रीं सर्वमोहिन्यै नमः। ॐ श्रीं अष्टाङ्गयोगिन्यै नमः। ॐ श्रीं देव्यै नमः। ॐ श्रीं निर्बीजध्यानगोचरायै नमः। ॐ श्रीं सर्वतीर्थस्थितायै नमः। ॐ श्रीं शुद्धायै नमः। ॐ श्रीं सर्वपर्वतवासिन्यै नमः। ॐ श्रीं वेदशास्त्रप्रभायै नमः। ॐ श्रीं देव्यै नमः। ॐ श्रीं षडङ्गादिपदक्रमायै नमः। ॐ श्रीं शिवायै नमः। ॐ श्रीं दात्रे नमः। ॐ श्रीं शुभानन्दायै नमः। ॐ श्रीं यज्ञकर्मस्वरूपिण्यै नमः। ॐ श्रीं व्रतिन्यै नमः। ॐ श्रीं मेनकायै नमः। ॐ श्रीं देव्यै नमः। ॐ श्रीं ब्रह्माण्यै नमः। ॐ श्रीं ब्रह्मचारिण्यै नमः। ॐ श्रीं एकाक्षरपरायै नमः। ॐ श्रीं तारायै नमः। ॐ श्रीं भवबन्धविनाशिन्यै नमः। ॐ श्रीं विश्वम्भरायै नमः। ॐ श्रीं धराधारायै नमः। ॐ श्रीं निराधारायै नमः। ॐ श्रीं अधिकस्वरायै नमः। ॐ श्रीं राकायै नमः। ॐ श्रीं कुह्वे नमः। ॐ श्रीं अमावास्यायै नमः। ॐ श्रीं पूर्णिमायै नमः। ॐ श्रीं अनुमत्यै नमः। ॐ श्रीं द्युतये नमः। ॐ श्रीं सिनीवाल्यै नमः। ॐ श्रीं शिवायै नमः। ॐ श्रीं अवस्यायै नमः। ॐ श्रीं वैश्वदेव्यै नमः। ॐ श्रीं पिसङ्गिलायै नमः। ॐ श्रीं पिप्पलायै नमः। ॐ श्रीं विशालाक्षै नमः। ॐ श्रीं रक्षोघ्न्यै नमः। ॐ श्रीं वृष्टिकारिण्यै नमः। ॐ श्रीं दुष्टविद्राविण्यै नमः। ॐ श्रीं देव्यै नमः। ॐ श्रीं सर्वोपद्रववारिण्यै नमः। ॐ श्रीं शारदायै नमः। ॐ श्रीं शरसन्धायै नमः। ॐ श्रीं सर्वशस्त्रस्वरूपिण्यै नमः। ॐ श्रीं युद्धमध्यस्थितायै नमः। ॐ श्रीं देव्यै नमः। ॐ श्रीं सर्वभूतप्रभञ्जन्यै नमः। ॐ श्रीं अयुद्धायै नमः। ॐ श्रीं युद्धरूपायै नमः। ॐ श्रीं शान्तायै नमः। ॐ श्रीं शान्तिस्वरूपिण्यै नमः। ॐ श्रीं गङ्गायै नमः। ॐ श्रीं सरस्वती वेणी यमुना नर्मदापगायै नमः। ॐ श्रीं समुद्रवसनावासायै नमः। ॐ श्रीं ब्रह्माण्डश्रेणिमेखलायै नमः। ॐ श्रीं पञ्चवक्त्रायै नमः। ॐ श्रीं दशभुजायै नमः। ॐ श्रीं शुद्धस्फटिकसन्निभायै नमः। ॐ श्रीं रक्तायै नमः। ॐ श्रीं कृष्णायै नमः। ॐ श्रीं सीतायै नमः। ॐ श्रीं पीतायै नमः। ॐ श्रीं सर्ववर्णायै नमः। ॐ श्रीं सर्ववर्णायै नमः। ॐ श्रीं निरीश्वर्यै नमः। ॐ श्रीं कालिकायै नमः। ॐ श्रीं चक्रिकायै नमः। ॐ श्रीं देव्यै नमः। ॐ श्रीं सत्यायै नमः। ॐ श्रीं वटुकास्थितायै नमः। ॐ श्रीं तरुण्यै नमः। ॐ श्रीं वारुण्यै नमः। ॐ श्रीं नार्यै नमः। ॐ श्रीं ज्येष्ठादेव्यै नमः। ॐ श्रीं सुरेश्वर्यै नमः। ॐ श्रीं विश्वम्भराधरायै नमः। ॐ श्रीं कर्त्र्यै नमः। ॐ श्रीं गणार्गलविभञ्जन्यै नमः। ॐ श्रीं सन्ध्यारात्रादिवाज्योत्स्नायै नमः। ॐ श्रीं कलाकाष्ठायै नमः। ॐ श्रीं निमेषिकायै नमः। ॐ श्रीं उर्व्यै नमः। ॐ श्रीं कात्यायन्यै नमः। ॐ श्रीं शुभ्रायै नमः। ॐ श्रीं संसारार्णवतारिण्यै नमः। ॐ श्रीं कपिलायै नमः। ॐ श्रीं कीलिकायै नमः। ॐ श्रीं अशोकायै नमः। ॐ श्रीं मल्लिकानवमल्लिकायै नमः। ॐ श्रीं देविकायै नमः। ॐ श्रीं नन्दिकायै नमः। ॐ श्रीं शान्तायै नमः। ॐ श्रीं भञ्जिकायै नमः। ॐ श्रीं भयभञ्जिकायै नमः। ॐ श्रीं कौशिक्यै नमः। ॐ श्रीं वैदिक्यै नमः। ॐ श्रीं देव्यै नमः। ॐ श्रीं सौर्यै नमः। ॐ श्रीं रूपाधिकायै नमः। ॐ श्रीं अतिभायै नमः। ॐ श्रीं दिग्वस्त्रायै नमः। ॐ श्रीं नववस्त्रायै नमः। ॐ श्रीं कन्यकायै नमः। ॐ श्रीं कमलोद्भवायै नमः। ॐ श्रीं श्रियै नमः। ॐ श्रीं सौम्यलक्षणायै नमः। ॐ श्रीं अतीतदुर्गायै नमः। ॐ श्रीं सूत्रप्रबोधिकायै नमः। ॐ श्रीं श्रद्धायै नमः। ॐ श्रीं मेधायै नमः। ॐ श्रीं कृतये नमः। ॐ श्रीं प्रज्ञायै नमः। ॐ श्रीं धारणायै नमः। ॐ श्रीं कान्त्यै नमः। ॐ श्रीं श्रुतये नमः। ॐ श्रीं श्रुतये नमः। ॐ श्रीं धृतये नमः। ॐ श्रीं धन्यायै नमः। ॐ श्रीं भूतये नमः। ॐ श्रीं इष्ट्यै नमः। ॐ श्रीं मनीषिण्यै नमः। ॐ श्रीं विरक्तये नमः। ॐ श्रीं व्यापिन्यै नमः। ॐ श्रीं मायायै नमः। ॐ श्रीं सर्वमायाप्रभञ्जन्यै नमः। ॐ श्रीं माहेन्द्रै नमः। ॐ श्रीं मन्त्रिण्यै नमः। ॐ श्रीं सिंह्यै नमः। ॐ ह्रीं इन्द्रजालस्वरूपिण्यै नमः। ॐ श्रीं अवस्थात्रयनिर्मुक्तायै नमः। ॐ श्रीं गुणत्रयविवर्जितायै नमः। ॐ श्रीं ईषणत्रयनिर्मुक्तायै नमः। ॐ श्रीं सर्वरोगविवर्जितायै नमः। ॐ श्रीं योगिध्यानान्तगम्यायै नमः। ॐ श्रीं योगध्यानपरायणायै नमः। ॐ श्रीं त्रयीशिखायै नमः। ॐ श्रीं विशेषज्ञायै नमः। ॐ श्रीं वेदान्तज्ञानरूपिण्यै नमः। ॐ श्रीं भारत्यै नमः। ॐ श्रीं कमलायै नमः। ॐ श्रीं भाषायै नमः। ॐ श्रीं पद्मायै नमः। ॐ श्रीं पद्मवत्यै नमः। ॐ श्रीं कृतये नमः। ॐ श्रीं गौतम्यै नमः। ॐ श्रीं गोमत्यै नमः। ॐ श्रीं गौर्यै नमः। ॐ श्रीं ईशानायै नमः। ॐ श्रीं हंसवाहिन्यै नमः। ॐ श्रीं नारायण्यै नमः। ॐ श्रीं प्रभाधारायै नमः। ॐ श्रीं जाह्नव्यै नमः। ॐ श्रीं शङ्करात्मजायै नमः। ॐ श्रीं चित्रघण्टायै नमः। ॐ श्रीं सुनन्दायै नमः। ॐ श्रीं श्रियै नमः। ॐ श्रीं मानव्यै नमः। ॐ श्रीं मनुसम्भवायै नमः। ॐ श्रीं स्तम्भिन्यै नमः। ॐ श्रीं क्षोभिण्यै नमः। ॐ श्रीं मार्यै नमः। ॐ श्रीं भ्रामिण्यै नमः। ॐ श्रीं शत्रुमारिण्यै नमः। ॐ श्रीं मोहिन्यै नमः। ॐ श्रीं द्वेषिण्यै नमः। ॐ श्रीं वीरायै नमः। ॐ श्रीं अघोरायै नमः। ॐ श्रीं रुद्ररूपिण्यै नमः। ॐ श्रीं रुद्रैकादशिन्यै नमः। ॐ श्रीं पुण्यायै नमः। ॐ श्रीं कल्याण्यै नमः। ॐ श्रीं लाभकारिण्यै नमः। ॐ श्रीं देवदुर्गायै नमः। ॐ श्रीं महादुर्गायै नमः। ॐ श्रीं स्वप्नदुर्गायै नमः। ॐ श्रीं अष्टभैरव्यै नमः। ॐ श्रीं सूर्यचन्द्राग्निरूपायै नमः। ॐ श्रीं ग्रहनक्षत्ररूपिण्यै नमः। ॐ श्रीं बिन्दुनादकलातीतायै नमः। ॐ श्रीं बिन्दुनादकलात्मिकायै नमः। ॐ श्रीं दशवायुजयाकारायै नमः। ॐ श्रीं कलाषोडशसंयुतायै नमः। ॐ श्रीं काश्यप्यै नमः। ॐ श्रीं कमलादेव्यै नमः। ॐ श्रीं नादचक्रनिवासिन्यै नमः। ॐ श्रीं मृडाधारायै नमः। ॐ श्रीं स्थिरायै नमः। ॐ श्रीं गुह्यायै नमः। ॐ श्रीं देविकायै नमः। ॐ श्रीं चक्ररूपिण्यै नमः। ॐ श्रीं अविद्यायै नमः। ॐ श्रीं सार्वर्यै नमः। ॐ श्रीं भुञ्जायै नमः। ॐ श्रीं जम्भासुरनिबर्हिण्यै नमः। ॐ श्रीं श्रीकायायै नमः। ॐ श्रीं श्रीकलायै नमः। ॐ श्रीं शुभ्रायै नमः। ॐ श्रीं कर्मनिर्मूलकारिण्यै नमः। ॐ श्रीं आदिलक्ष्म्यै नमः। ॐ श्रीं गुणाधारायै नमः। ॐ श्रीं पञ्चब्रह्मात्मिकायै नमः। ॐ श्रीं परायै नमः। ॐ श्रीं श्रुतये नमः। ॐ श्रीं ब्रह्ममुखावासायै नमः। ॐ श्रीं सर्वसम्पत्तिरूपिण्यै नमः। ॐ श्रीं मृतसञ्जीवन्यै नमः। ॐ श्रीं मैत्र्यै नमः। ॐ श्रीं कामिन्यै नमः। ॐ श्रीं कामवर्जितायै नमः। ॐ श्रीं निर्वाणमार्गदायै नमः। ॐ श्रीं देव्यै नमः। ॐ श्रीं हंसिन्यै नमः। ॐ श्रीं कासिकायै नमः। ॐ श्रीं क्षमायै नमः। ॐ श्रीं सपर्यायै नमः। ॐ श्रीं गुणिन्यै नमः। ॐ श्रीं भिन्नायै नमः। ॐ श्रीं निर्गुणायै नमः। ॐ श्रीं खण्डिताशुभायै नमः। ॐ श्रीं स्वामिन्यै नमः। ॐ श्रीं वेदिन्यै नमः। ॐ श्रीं सुख्यायै नमः। ॐ श्रीं शाम्बर्यै नमः। ॐ श्रीं चक्रधारिण्यै नमः। ॐ श्रीं दण्डिन्यै नमः। ॐ श्रीं मुण्डिन्यै नमः। ॐ श्रीं व्याघ्र्यै नमः। ॐ श्रीं शिखिन्यै नमः। ॐ श्रीं सोमहन्तये नमः। ॐ श्रीं चिन्तामणये नमः। ॐ श्रीं चिदानन्दायै नमः। ॐ श्रीं पञ्चबाणप्रबोधिन्यै नमः। ॐ श्रीं बाणस्त्रेणये नमः। ॐ श्रीं सहस्राक्षै नमः। ॐ श्रीं सहस्रभुजपादुकायै नमः। ॐ श्रीं सन्ध्याबलये नमः। ॐ श्रीं त्रिसन्ध्याख्यायै नमः। ॐ श्रीं ब्रह्माण्डमणिभूषणायै नमः। ॐ श्रीं वासव्यै नमः। ॐ श्रीं वारुणीसेनायै नमः। ॐ श्रीं कुलिकायै नमः। ॐ श्रीं मन्त्ररञ्जिन्यै नमः। ॐ श्रीं जितप्राणस्वरूपायै नमः। ॐ श्रीं कान्तायै नमः। ॐ श्रीं काम्यवरप्रदायै नमः। ॐ श्रीं मन्त्रब्राह्मणविद्यार्थायै नमः। ॐ श्रीं नादरूपायै नमः। ॐ श्रीं हविष्मत्यै नमः। ॐ श्रीं अधर्वणिश्रुतये नमः। ॐ श्रीं शून्यायै नमः। ॐ श्रीं कल्पनावर्जितायै नमः। ॐ श्रीं सत्यै नमः। ॐ श्रीं सत्ताजातये नमः। ॐ श्रीं प्रमायै नमः। ॐ श्रीं अमेयायै नमः। ॐ श्रीं अप्रमितये नमः। ॐ श्रीं प्राणदायै नमः। ॐ श्रीं गतये नमः। ॐ श्रीं अपर्णायै नमः। ॐ श्रीं पञ्चवर्णायै नमः। ॐ श्रीं सर्वदायै नमः। ॐ श्रीं भुवनेश्वर्यै नमः। ॐ श्रीं त्रैलोक्यमोहिन्यै नमः। ॐ श्रीं विद्यायै नमः। ॐ श्रीं सर्वभर्त्यै नमः। ॐ श्रीं क्षरायै नमः। ॐ श्रीं अक्षरायै नमः। ॐ श्रीं हिरण्यवर्णायै नमः। ॐ श्रीं हरिण्यै नमः। ॐ श्रीं सर्वोपद्रवनाशिन्यै नमः। ॐ श्रीं कैवल्यपदवीरेखायै नमः। ॐ श्रीं सूर्यमण्डलसंस्थितायै नमः। ॐ श्रीं सोममण्डलमध्यस्थायै नमः। ॐ श्रीं वह्निमण्डलसंस्थितायै नमः। ॐ श्रीं वायुमण्डलमध्यस्थायै नमः। ॐ श्रीं व्योममण्डलसंस्थितायै नमः। ॐ श्रीं चक्रिकायै नमः। ॐ श्रीं चक्रमध्यस्थायै नमः। ॐ श्रीं चक्रमार्गप्रवर्तिन्यै नमः। ॐ श्रीं कोकिलाकुलचक्रेशायै नमः। ॐ श्रीं पक्षतये नमः। ॐ श्रीं पङ्क्तिपावनायै नमः। ॐ श्रीं सर्वसिद्धान्तमार्गस्थायै नमः। ॐ श्रीं षड्वर्णावरवर्जितायै नमः। ॐ श्रीं शतरुद्रहरायै नमः। ॐ श्रीं हन्त्रे नमः। ॐ श्रीं सर्वसंहारकारिण्यै नमः। ॐ श्रीं पुरुषायै नमः। ॐ श्रीं पौरुष्यै नमः। ॐ श्रीं तुष्टये नमः। ॐ श्रीं सर्वतन्त्रप्रसूतिकायै नमः। ॐ श्रीं अर्धनारीश्वर्यै नमः। ॐ श्रीं देव्यै नमः। ॐ श्रीं सर्वविद्याप्रदायिन्यै नमः। ॐ श्रीं भार्गव्यै नमः। ॐ श्रीं याजुषीविद्यायै नमः। ॐ श्रीं भूजुषीविद्यायै नमः। ॐ श्रीं सर्वोपनिषदास्थितायै नमः। ॐ श्रीं व्योमकेशायै नमः। ॐ श्रीं अखिलप्राणायै नमः। ॐ श्रीं पञ्चकोशविलक्षणायै नमः। ॐ श्रीं पञ्चकोशात्मिकायै नमः। ॐ श्रीं प्रतीचे नमः। ॐ श्रीं पञ्चब्रह्मात्मिकायै नमः। ॐ श्रीं शिवायै नमः। ॐ श्रीं जगज्जराजनित्रे नमः। ॐ श्रीं पञ्चकर्मप्रसूतिकायै नमः। ॐ श्रीं वाग्देव्यै नमः। ॐ श्रीं आभरणाकारायै नमः। ॐ श्रीं सर्वकाम्यस्थितास्थितये नमः। ॐ श्रीं अष्टादशचतुष्षष्टिपीठिकाविद्यायुतायै नमः। ॐ श्रीं कालिकाकर्षणश्यामायै नमः। ॐ श्रीं यक्षिण्यै नमः। ॐ श्रीं किन्नरेश्वर्यै नमः। ॐ श्रीं केतक्यै नमः। ॐ श्रीं मल्लिकायै नमः। ॐ श्रीं अशोकायै नमः। ॐ श्रीं वाराह्यै नमः। ॐ श्रीं धरण्यै नमः। ॐ श्रीं ध्रुवायै नमः। ॐ श्रीं नारसिंह्यै नमः। ॐ श्रीं महोग्रास्यायै नमः। ॐ श्रीं भक्तानामार्तिनाशिन्यै नमः। ॐ श्रीं अन्तर्बलायै नमः। ॐ श्रीं स्थिरायै नमः। ॐ श्रीं लक्ष्म्यै नमः। ॐ श्रीं जरामरणनाशिन्यै नमः। ॐ श्रीं श्रीरञ्जितायै नमः। ॐ श्रीं महाकायायै नमः। ॐ श्रीं सोमसूर्याग्निलोचनायै नमः। ॐ श्रीं अदितये नमः। ॐ श्रीं देवमात्रे नमः। ॐ श्रीं अष्टपुत्रायै नमः। ॐ श्रीं अष्टयोगिन्यै नमः। ॐ श्रीं अष्टप्रकृतये नमः। ॐ श्रीं अष्टाष्टविभ्राजद्विकृताकृतये नमः। ॐ श्रीं दुर्भिक्षध्वंसिन्यै नमः। ॐ श्रीं सीतायै नमः। ॐ श्रीं सत्यायै नमः। ॐ श्रीं रुक्मिण्यै नमः। ॐ श्रीं ख्यातिजायै नमः। ॐ श्रीं भार्गव्यै नमः। ॐ श्रीं देवयोनये नमः। ॐ श्रीं तपस्विन्यै नमः। ॐ श्रीं शाकम्भर्यै नमः। ॐ श्रीं महासोणायै नमः। ॐ श्रीं गरुडोपरिसंस्थितायै नमः। ॐ श्रीं सिंहगायै नमः। ॐ श्रीं व्याघ्रगायै नमः। ॐ श्रीं वायुगायै नमः। ॐ श्रीं महाद्रिगायै नमः। ॐ श्रीं अकारादिक्षकारान्तायै नमः। ॐ श्रीं सर्वविद्याधिदेवतायै नमः। ॐ श्रीं मन्त्रव्याख्याननिपुणायै नमः। ॐ श्रीं ज्योतिशास्त्रैकलोचनायै नमः। ॐ श्रीं इडापिङ्गलिकामध्यसुषुम्नायै नमः। ॐ श्रीं ग्रन्थिभेदिन्यै नमः। ॐ श्रीं कालचक्राश्रयोपेतायै नमः। ॐ श्रीं कालचक्रस्वरूपिण्यै नमः। ॐ श्रीं वैसारद्यै नमः। ॐ श्रीं मतिश्रेष्ठायै नमः। ॐ श्रीं वरिष्ठायै नमः। ॐ श्रीं सर्वदीपिकायै नमः। ॐ श्रीं वैनायक्यै नमः। ॐ श्रीं वरारोहायै नमः। ॐ श्रीं श्रोणिवेलायै नमः। ॐ श्रीं बहिर्वलये नमः। ॐ श्रीं जम्भिन्यै नमः। ॐ श्रीं जृम्भिण्यै नमः। ॐ श्रीं जम्भकारिण्यै नमः। ॐ श्रीं गणकारिकायै नमः। ॐ श्रीं शरण्यै नमः। ॐ श्रीं चक्रिकायै नमः। ॐ श्रीं अनन्तायै नमः। ॐ श्रीं सर्वव्याधिचिकित्सक्यै नमः। ॐ श्रीं देवक्यै नमः। ॐ श्रीं देवसङ्काशायै नमः। ॐ श्रीं वारिधये नमः। ॐ श्रीं करुणाकरायै नमः। ॐ श्रीं सर्वर्यै नमः। ॐ श्रीं सर्वसम्पन्नायै नमः। ॐ श्रीं सर्वपापप्रभञ्जन्यै नमः। ॐ श्रीं एकमात्रायै नमः। ॐ श्रीं द्विमात्रायै नमः। ॐ श्रीं त्रिमात्रायै नमः। ॐ श्रीं अपरायै नमः। ॐ श्रीं अर्धमात्रायै नमः। ॐ श्रीं परायै नमः। ॐ श्रीं सूक्ष्मायै नमः। ॐ श्रीं सूक्ष्मार्धार्धपरायै नमः। ॐ श्रीं एकवीरायै नमः। ॐ श्रीं विशेषाख्यायै नमः। ॐ श्रीं षष्ठीदेव्यै नमः। ॐ श्रीं मनस्विन्यै नमः। ॐ श्रीं नैष्कर्म्यायै नमः। ॐ श्रीं निष्कलालोकायै नमः। ॐ श्रीं ज्ञानकर्माधिकायै नमः। ॐ श्रीं गुणायै नमः। ॐ श्रीं सम्बन्ध्वानन्दसन्दोहायै नमः। ॐ श्रीं व्योमाकारायै नमः। ॐ श्रीं अनिरूपितायै नमः। ॐ श्रीं गद्यपद्यात्मिकायै नमः। ॐ श्रीं वाण्यै नमः। ॐ श्रीं सर्वालङ्कारसंयुतायै नमः। ॐ श्रीं साधुबन्धपदन्यासायै नमः। ॐ श्रीं सर्वौकसे नमः। ॐ श्रीं घटिकावलये नमः। ॐ श्रीं षट्कर्मिण्यै नमः। ॐ श्रीं कर्कशाकारायै नमः। ॐ श्रीं सर्वकर्मविवर्जितायै नमः। ॐ श्रीं आदित्यवर्णायै नमः। ॐ श्रीं अपर्णायै नमः। ॐ श्रीं कामिन्यै नमः। ॐ श्रीं वररूपिण्यै नमः। ॐ श्रीं ब्रह्माण्यै नमः। ॐ श्रीं ब्रह्मसन्तानायै नमः। ॐ श्रीं वेदवागीश्वर्यै नमः। ॐ श्रीं शिवायै नमः। ॐ श्रीं पुराणन्यायमीमांसाधर्मशास्त्रागमश्रुतायै नमः। ॐ श्रीं सद्योवेदवत्यै नमः। ॐ श्रीं सर्वायै नमः। ॐ श्रीं हंस्यै नमः। ॐ श्रीं विद्याधिदेवतायै नमः। ॐ श्रीं विश्वेश्वर्यै नमः। ॐ श्रीं जगद्धात्रै नमः। ॐ श्रीं विश्वनिर्माणकारिण्यै नमः। ॐ श्रीं वैदिक्यै नमः। ॐ श्रीं वेदरूपायै नमः। ॐ श्रीं कालिकायै नमः। ॐ श्रीं कालरूपिण्यै नमः। ॐ श्रीं नारायण्यै नमः। ॐ श्रीं महादेव्यै नमः। ॐ श्रीं सर्वतत्त्वप्रवर्तिन्यै नमः। ॐ श्रीं हिरण्यवर्णरूपायै नमः। ॐ श्रीं हिरण्यपदसम्भवायै नमः। ॐ श्रीं कैवल्यपदव्यै नमः। ॐ श्रीं पुण्यायै नमः। ॐ श्रीं कैवल्यज्ञानलक्षितायै नमः। ॐ श्रीं ब्रह्मसम्पत्तिरूपायै नमः। ॐ श्रीं ब्रह्मसम्पत्तिकारिण्यै नमः। ॐ श्रीं वारुण्यै नमः। ॐ श्रीं वारुणाराध्यायै नमः। ॐ श्रीं सर्वकर्मप्रवर्तिन्यै नमः। ॐ श्रीं एकाक्षरपरायै नमः। ॐ श्रीं अयुक्तायै नमः। ॐ श्रीं सर्वदारिद्र्यभञ्जिन्यै नमः। ॐ श्रीं पाशाङ्कुशान्वितायै नमः। ॐ श्रीं दिव्यायै नमः। ॐ श्रीं वीणाव्याख्याक्षसूत्रभृते नमः। ॐ श्रीं एकमूर्त्यै नमः। ॐ श्रीं त्रयीमूर्त्यै नमः। ॐ श्रीं मधुकैटभभञ्जिन्यै नमः। ॐ श्रीं साङ्ख्यायै नमः। ॐ श्रीं साङ्ख्यवत्यै नमः। ॐ श्रीं ज्वालायै नमः। ॐ श्रीं ज्वलन्त्यै नमः। ॐ श्रीं कामरूपिण्यै नमः। ॐ श्रीं जाग्रत्यै नमः। ॐ श्रीं सर्वसम्पत्तये नमः। ॐ श्रीं सुषुप्तायै नमः। ॐ श्रीं श्रेष्ठदायिन्यै नमः। ॐ श्रीं कपालिन्यै नमः। ॐ श्रीं महादंष्ट्रायै नमः। ॐ श्रीं भ्रुकुटीकुटिलासनायै नमः। ॐ श्रीं सर्वावासायै नमः। ॐ श्रीं सुवासायै नमः। ॐ श्रीं बृहत्यै नमः। ॐ श्रीं अष्टयै नमः। ॐ श्रीं शक्वर्यै नमः। ॐ श्रीं छन्दोगणप्रतिष्ठायै नमः। ॐ श्रीं कल्माष्यै नमः। ॐ श्रीं करुणात्मिकायै नमः। ॐ श्रीं चक्षुष्मत्यै नमः। ॐ श्रीं महाघोषायै नमः। ॐ श्रीं खड्गचर्मधरायै नमः। ॐ श्रीं असनये नमः। ॐ श्रीं शिल्पवैचित्रविद्योतायै नमः। ॐ श्रीं सर्वतोभद्रवासिन्यै नमः। ॐ श्रीं अचिन्त्यलक्षणाकारायै नमः। ॐ श्रीं सूत्रभाष्यनिबन्धनायै नमः। ॐ श्रीं सर्वसेवार्धसम्पत्तये नमः। ॐ श्रीं सर्वशास्त्रार्धमातृकायै नमः। ॐ श्रीं अकारादिक्षकारान्तसर्ववर्णकृतस्थलायै नमः। ॐ श्रीं सर्वलक्ष्म्यै नमः। ॐ श्रीं सदानन्दायै नमः। ॐ श्रीं सारविद्यायै नमः। ॐ श्रीं सदाशिवायै नमः। ॐ श्रीं सर्वज्ञायै नमः। ॐ श्रीं सर्वशक्त्यै नमः। ॐ श्रीं खेचरीरूपगायै नमः। ॐ श्रीं उच्छ्रितायै नमः। ॐ श्रीं अणिमादिगुणोपेतायै नमः। ॐ श्रीं पराकाष्ठायै नमः। ॐ श्रीं परागतये नमः। ॐ श्रीं हंसयुक्तविमानस्थायै नमः। ॐ श्रीं हंसारूढायै नमः। ॐ श्रीं शशिप्रभायै नमः। ॐ श्रीं भवान्यै नमः। ॐ श्रीं वासनाशक्त्यै नमः। ॐ श्रीं आकृतिस्थाखिलायै नमः। ॐ श्रीं अखिलायै नमः। ॐ श्रीं तन्त्रहेतवे नमः। ॐ श्रीं विचित्राङ्ग्यै नमः। ॐ श्रीं व्योमगङ्गाविनोदिन्यै नमः। ॐ श्रीं वर्षायै नमः। ॐ श्रीं वार्षिकायै नमः। ॐ श्रीं ऋग्यजुस्सामरूपिण्यै नमः। ॐ श्रीं महानद्यै नमः। ॐ श्रीं नदीपुण्यायै नमः। ॐ श्रीं अगण्यपुण्यगुणक्रियायै नमः। ॐ श्रीं समाधिगतलभ्यार्थायै नमः। ॐ श्रीं श्रोतव्यायै नमः। ॐ श्रीं स्वप्रियायै नमः। ॐ श्रीं घृणायै नमः। ॐ श्रीं नामाक्षरपरायै नमः। ॐ श्रीं उपसर्गनखाञ्चितायै नमः। ॐ श्रीं निपातोरुद्वयी जङ्घायै नमः। ॐ श्रीं मातृकायै नमः। ॐ श्रीं मन्त्ररूपिण्यै नमः। ॐ श्रीं आसीनायै नमः। ॐ श्रीं शयनायै नमः। ॐ श्रीं तिष्ठन्त्यै नमः। ॐ श्रीं धावनाधिकायै नमः। ॐ श्रीं लक्षलक्षणयोगाध्यायै नमः। ॐ श्रीं ताद्रूप्यगणनाकृतयै नमः। ॐ श्रीं एकरूपायै नमः। ॐ श्रीं नैकरूपायै नमः। ॐ श्रीं तस्यै नमः। ॐ श्रीं इन्दुरूपायै नमः। ॐ श्रीं तदाकृतये नमः। ॐ श्रीं समासतद्धिताकारायै नमः। ॐ श्रीं विभक्तिवचनात्मिकायै नमः। ॐ श्रीं स्वाहाकारायै नमः। ॐ श्रीं स्वधाकारायै नमः। ॐ श्रीं पत्यङ्गार्थनन्दिन्यै नमः। ॐ श्रीं गम्भीरायै नमः। ॐ श्रीं गहनायै नमः। ॐ श्रीं गुह्यायै नमः। ॐ श्रीं योनिलिङ्गार्धधारिण्यै नमः। ॐ श्रीं शेषवासुकीसंसेव्यायै नमः। ॐ श्रीं चपलायै नमः। ॐ श्रीं वरवर्णिन्यै नमः। ॐ श्रीं कारुण्याकारसम्पत्तये नमः। ॐ श्रीं कीलकृते नमः। ॐ श्रीं मन्त्रकीलिकायै नमः। ॐ श्रीं शक्तिबीजात्मिकायै नमः। ॐ श्रीं सर्वमन्त्रेष्ठायै नमः। ॐ श्रीं अक्षयकामनायै नमः। ॐ श्रीं आग्नेयै नमः। ॐ श्रीं पार्थिवायै नमः। ॐ श्रीं आप्यायै नमः। ॐ श्रीं वायव्यायै नमः। ॐ श्रीं व्योमकेतनायै नमः। ॐ श्रीं सत्यज्ञानात्मिकानन्दायै नमः। ॐ श्रीं ब्राह्म्यै नमः। ॐ श्रीं ब्रह्मणे नमः। ॐ श्रीं सनातन्यै नमः। ॐ श्रीं अविद्यावासनायै नमः। ॐ श्रीं मायाप्रकृतये नमः। ॐ श्रीं सर्वमोहिन्यै नमः। ॐ श्रीं शक्तये नमः। ॐ श्रीं धारणशक्तये नमः। ॐ श्रीं चिदचिच्चक्तियोगिन्यै नमः। ॐ श्रीं वक्त्रारुणायै नमः। ॐ श्रीं महामायायै नमः। ॐ श्रीं मरीचये नमः। ॐ श्रीं मदमर्दिन्यै नमः। ॐ श्रीं विराजे नमः। ॐ श्रीं स्वाहायै नमः। ॐ श्रीं स्वधायै नमः। ॐ श्रीं शुद्धायै नमः। ॐ श्रीं निरूपास्तये नमः। ॐ श्रीं सुभक्तिगायै नमः। ॐ श्रीं निरूपिताद्वयी विद्यायै नमः। ॐ श्रीं नित्यानित्यस्वरूपिण्यै नमः। ॐ श्रीं वैराजमार्गसञ्चारायै नमः। ॐ श्रीं सर्वसत्पददर्शिन्यै नमः। ॐ श्रीं जालन्धर्यै नमः। ॐ श्रीं मृणान्यै नमः। ॐ श्रीं भवान्यै नमः। ॐ श्रीं भवभञ्जिन्यै नमः। ॐ श्रीं त्रैकालिकज्ञानतन्तवे नमः। ॐ श्रीं त्रिकालज्ञानदायिन्यै नमः। ॐ श्रीं नादातीतायै नमः। ॐ श्रीं स्मृतये नमः। ॐ श्रीं प्रज्ञायै नमः। ॐ श्रीं धात्रीरूपायै नमः। ॐ श्रीं त्रिपुष्करायै नमः। ॐ श्रीं पराजितायै नमः। ॐ श्रीं विधानज्ञायै नमः। ॐ श्रीं विशेषितगुणात्मिकायै नमः। ॐ श्रीं हिरण्यकेशिन्यै नमः। ॐ श्रीं हेमब्रह्मसूत्रविचक्षणायै नमः। ॐ श्रीं असङ्ख्येयपरार्धान्तस्वरव्यञ्जनवैखर्यै नमः। ॐ श्रीं मधुजिह्वायै नमः। ॐ श्रीं मधुमत्यै नमः। ॐ श्रीं मधुमासोदयायै नमः। ॐ श्रीं मधवे नमः। ॐ श्रीं माधव्यै नमः। ॐ श्रीं महाभागायै नमः। ॐ श्रीं मेघगम्भीरनिस्वनायै नमः। ॐ श्रीं ब्रह्मविष्णुमहेशादिज्ञातव्यार्थविशेषगायै नमः। ॐ श्रीं नाभौ वह्निशिखाकारायै नमः। ॐ श्रीं ललाटे चन्द्रसन्निभायै नमः। ॐ श्रीं भ्रूमध्ये भास्कराकारायै नमः। ॐ श्रीं हृदि सर्वताराकृतये नमः। ॐ श्रीं कृत्तिकादिभरण्यन्त नक्षत्रेश्चार्चितोदकायै नमः। ॐ श्रीं ग्रहविद्यात्मिकायै नमः। ॐ श्रीं ज्योतिषे नमः। ॐ श्रीं ज्योतिर्विदे नमः। ॐ श्रीं मतिजीविकायै नमः। ॐ श्रीं ब्रह्माण्डगर्भिण्यै नमः। ॐ श्रीं बालायै नमः। ॐ श्रीं सप्तावरणदेवतायै नमः। ॐ श्रीं वैराजोत्तमसाम्राज्यायै नमः। ॐ श्रीं कुमारकुशलोदयायै नमः। ॐ श्रीं बगलायै नमः। ॐ श्रीं भ्रमराम्बायै नमः। ॐ श्रीं शिवदूत्यै नमः। ॐ श्रीं शिवात्मिकायै नमः। ॐ श्रीं मेरुविन्ध्यातिसंस्थानायै नमः। ॐ श्रीं काश्मीरपुरवासिन्यै नमः। ॐ श्रीं योगनिद्रायै नमः। ॐ श्रीं महानिद्रायै नमः। ॐ श्रीं विनिद्रायै नमः। ॐ श्रीं राक्षसाश्रितायै नमः। ॐ श्रीं सुवर्णदायै नमः। ॐ श्रीं महागङ्गायै नमः। ॐ श्रीं पञ्चाख्यायै नमः। ॐ श्रीं पञ्चसंहतये नमः। ॐ श्रीं सुप्रजातायै नमः। ॐ श्रीं सुवीरायै नमः। ॐ श्रीं सुपोषायै नमः। ॐ श्रीं सुपतये नमः। ॐ श्रीं शिवायै नमः। ॐ श्रीं सुगृहायै नमः। ॐ श्रीं रक्तबीजान्तायै नमः। ॐ श्रीं हतकन्दर्पजीविकायै नमः। ॐ श्रीं समुद्रव्योममध्यस्थायै नमः। ॐ श्रीं समबिन्दुसमाश्रयायै नमः। ॐ श्रीं सौभाग्यरसजीवातवे नमः। ॐ श्रीं सारसारविवेकदृशे नमः। ॐ श्रीं त्रिवल्यादिसुपुष्टाङ्गायै नमः। ॐ श्रीं भारत्यै नमः। ॐ श्रीं भरताश्रितायै नमः। ॐ श्रीं नादब्रह्ममयी विद्यायै नमः। ॐ श्रीं ज्ञानब्रह्ममयी परायै नमः। ॐ श्रीं ब्रह्मनाड्यै नमः। ॐ श्रीं निरुक्तये नमः। ॐ श्रीं ब्रह्मकैवल्यसाधनायै नमः। ॐ श्रीं कालिकेयमहोदारवीर्यविक्रमरूपिण्यै नमः। ॐ श्रीं वडवाग्निशिखावक्त्रायै नमः। ॐ श्रीं महाकवलतर्पणायै नमः। ॐ श्रीं महाभूतायै नमः। ॐ श्रीं महादर्पायै नमः। ॐ श्रीं महासारायै नमः। ॐ श्रीं महाक्रतवे नमः। ॐ श्रीं पञ्चभूतमहाग्रासायै नमः। ॐ श्रीं पञ्चभूतादिदेवतायै नमः। ॐ श्रीं सर्वप्रमाणायै नमः। ॐ श्रीं सम्पत्तये नमः। ॐ श्रीं सर्वरोगप्रतिक्रियायै नमः। ॐ श्रीं ब्रह्माण्डान्तर्बहिर्व्याप्तायै नमः। ॐ श्रीं विष्णुवक्षोविभूषिण्यै नमः। ॐ श्रीं शाङ्कर्यै नमः। ॐ श्रीं निधिवक्त्रस्थायै नमः। ॐ श्रीं प्रवरायै नमः। ॐ श्रीं वरहेतुक्यै नमः। ॐ श्रीं हेममालायै नमः। ॐ श्रीं शिखामालायै नमः। ॐ श्रीं त्रिशिखायै नमः। ॐ श्रीं पञ्चलोचनायै नमः। ॐ श्रीं सर्वागमसदाचारमर्यादायै नमः। ॐ श्रीं यातुभञ्जिन्यै नमः। ॐ श्रीं पुण्यश्लोकप्रबन्धाढ्यायै नमः। ॐ श्रीं सर्वान्तर्यामिरूपिण्यै नमः। ॐ श्रीं सामगानसमाराध्यायै नमः। ॐ श्रीं स्रोतकर्णरसायनायै नमः। ॐ श्रीं जीवलोकैकजीवातवे नमः। ॐ श्रीं भद्रोदारविलोकनायै नमः। ॐ श्रीं तडित्कोटिलसत्कान्त्यै नमः। ॐ श्रीं तरुण्यै नमः। ॐ श्रीं हरिसुन्दर्यै नमः। ॐ श्रीं मेननेत्रायै नमः। ॐ श्रीं इन्द्राक्षै नमः। ॐ श्रीं विशालाक्षै नमः। ॐ श्रीं सुमङ्गलायै नमः। ॐ श्रीं सर्वमङ्गलसम्पन्नायै नमः। ॐ श्रीं साक्षान्मङ्गलदेवतायै नमः। ॐ श्रीं देहहृद्दीपिकायै नमः। ॐ श्रीं दीप्तये नमः। ॐ श्रीं जिह्वपापप्रणाशिन्यै नमः। ॐ श्रीं अर्धचन्द्रोल्लसद्दंष्ट्रायै नमः। ॐ श्रीं यज्ञवाटीविलासिन्यै नमः। ॐ श्रीं महादुर्गायै नमः। ॐ श्रीं महोत्साहायै नमः। ॐ श्रीं महादेवबलोदयायै नमः। ॐ श्रीं डाकिनीड्यायै नमः। ॐ श्रीं शाकिनीड्यायै नमः। ॐ श्रीं साकिनीड्यायै नमः। ॐ श्रीं समस्तजुषे नमः। ॐ श्रीं निरङ्कुशायै नमः। ॐ श्रीं नाकिवन्द्यायै नमः। ॐ श्रीं षडाधाराधिदेवतायै नमः। ॐ श्रीं भुवनज्ञाननिःश्रेणये नमः। ॐ श्रीं भुवनाकारवल्लर्यै नमः। ॐ श्रीं शाश्वत्यै नमः। ॐ श्रीं शाश्वताकारायै नमः। ॐ श्रीं लोकानुग्रहकारिण्यै नमः। ॐ श्रीं सारस्यै नमः। ॐ श्रीं मानस्यै नमः। ॐ श्रीं हंस्यै नमः। ॐ श्रीं हंसलोकप्रदायिन्यै नमः। ॐ श्रीं चिन्मुद्रालङ्कृतकरायै नमः। ॐ श्रीं कोटिसूर्यसमप्रभायै नमः। ॐ श्रीं सुखप्राणिशिरोरेखायै नमः। ॐ श्रीं सददृष्टप्रदायिन्यै नमः। ॐ श्रीं सर्वसाङ्कर्यदोषघ्न्यै नमः। ॐ श्रीं ग्रहोपद्रवनाशिन्यै नमः। ॐ श्रीं क्षुद्रजन्तुभयज्ञै नमः। ॐ श्रीं विषरोगादिभञ्जन्यै नमः। ॐ श्रीं सदा शान्तायै नमः। ॐ श्रीं सदा शुद्धायै नमः। ॐ श्रीं गृहच्छिद्रनिवारिण्यै नमः। ॐ श्रीं कलिदोषप्रशमन्यै नमः। ॐ श्रीं कोलाहलपुरस्थितायै नमः। ॐ श्रीं गौर्यै नमः। ॐ श्रीं लाक्षणिक्यै नमः। ॐ श्रीं मुख्यायै नमः। ॐ श्रीं जगन्याकृतिवर्जितायै नमः। ॐ श्रीं मायायै नमः। ॐ श्रीं विद्यायै नमः। ॐ श्रीं मूलभूतायै नमः। ॐ श्रीं वासव्यै नमः। ॐ श्रीं विष्णुचेतनायै नमः। ॐ श्रीं वादिन्यै नमः। ॐ श्रीं वसुरूपायै नमः। ॐ श्रीं वसुरत्नपरिच्छदायै नमः। ॐ श्रीं छान्दस्यै नमः। ॐ श्रीं चन्द्रहृदयायै नमः। ॐ श्रीं मन्त्रस्वच्छन्दभैरव्यै नमः। ॐ श्रीं वनमालायै नमः। ॐ श्रीं वैजयन्त्यै नमः। ॐ श्रीं पञ्चदिव्यायुधात्मिकायै नमः। ॐ श्रीं पीताम्बरमय्यै नमः। ॐ श्रीं चञ्चत्कौस्तुभायै नमः। ॐ श्रीं हरिकामिन्यै नमः। ॐ श्रीं नित्यायै नमः। ॐ श्रीं तथ्यायै नमः। ॐ श्रीं रमायै नमः। ॐ श्रीं रामायै नमः। ॐ श्रीं रमण्यै नमः। ॐ श्रीं मृत्युभञ्जन्यै नमः। ॐ श्रीं ज्येष्ठायै नमः। ॐ श्रीं काष्ठायै नमः। ॐ श्रीं धनिष्ठान्तायै नमः। ॐ श्रीं शराङ्ग्यै नमः। ॐ श्रीं निर्गुणप्रियायै नमः। ॐ श्रीं मैत्रेयायै नमः। ॐ श्रीं मित्रविन्दायै नमः। ॐ श्रीं शेषशेषकलशयायै नमः। ॐ श्रीं वाराणसीवासलभ्यायै नमः। ॐ श्रीं आर्यावर्तजनस्तुतायै नमः। ॐ श्रीं जगदुत्पत्तिसंस्थानसंहारत्रयकारणायै नमः। ॐ श्रीं तुभ्यं नमः। ॐ श्रीं अम्बायै नमः। ॐ श्रीं विष्णुसर्वस्वायै नमः। ॐ श्रीं महेश्वर्यै नमः। ॐ श्रीं सर्वलोकानां जनन्यै नमः। ॐ श्रीं पुण्यमूर्तये नमः। ॐ श्रीं सिद्धलक्ष्म्यै नमः। ॐ श्रीं महाकाल्यै नमः। ॐ श्रीं महालक्ष्म्यै नमः। ॐ श्रीं सद्योजातादिपञ्चाग्निरूपायै नमः। ॐ श्रीं पञ्चकपञ्चकायै नमः। ॐ श्रीं यन्त्रलक्ष्म्यै नमः। ॐ श्रीं भवत्यै नमः। ॐ श्रीं आदये नमः। ॐ श्रीं आद्याद्यायै नमः। ॐ श्रीं सृष्ट्यादिकारणाकारविततये नमः। ॐ श्रीं दोषवर्जितायै नमः। ॐ श्रीं जगल्लक्ष्म्यै नमः। ॐ श्रीं जगन्मात्रे नमः। ॐ श्रीं विष्णुपत्न्यै नमः। ॐ श्रीं नवकोटिमहाशक्तिसमुपास्य पदाम्बुजायै नमः। ॐ श्रीं कनत्सौवर्णरत्नाढ्य सर्वाभरणभूषितायै नमः। ॐ श्रीं अनन्तानित्यमहिष्यै नमः। ॐ श्रीं प्रपञ्चेश्वर्यनायक्यै नमः। ॐ श्रीं अत्युच्छ्रितपदान्तस्थायै नमः। ॐ श्रीं परमव्योमनायक्यै नमः। ॐ श्रीं नाकपृष्ठगताराध्यायै नमः। ॐ श्रीं विष्णुलोकविलासिन्यै नमः। ॐ श्रीं वैकुण्ठराजमहिष्यै नमः। ॐ श्रीं श्रीरङ्गनगराश्रितायै नमः। ॐ श्रीं रङ्गनायक्यै नमः। ॐ श्रीं भूपुत्रे नमः। ॐ श्रीं कृष्णायै नमः। ॐ श्रीं वरदवल्लभायै नमः। ॐ श्रीं कोटिब्रह्मादिसंसेव्यायै नमः। ॐ श्रीं कोटिरुद्रादिकीर्तितायै नमः। ॐ श्रीं मातुलुङ्गमयं खेटं बिभ्रत्यै नमः। ॐ श्रीं सौवर्णचषकं बिभ्रत्यै नमः। ॐ श्रीं पद्मद्वयं दधानायै नमः। ॐ श्रीं पूर्णकुम्भं बिभ्रत्यै नमः। ॐ श्रीं कीरं दधानायै नमः। ॐ श्रीं वरदाभये ददानायै नमः। ॐ श्रीं पाशं बिभ्रत्यै नमः। ॐ श्रीं अङ्कुशं बिभ्रत्यै नमः। ॐ श्रीं शङ्खं वहन्त्यै नमः। ॐ श्रीं चक्रं वहन्त्यै नमः। ॐ श्रीं शूलं वहन्त्यै नमः। ॐ श्रीं कृपाणिकां वहन्त्यै नमः। ॐ श्रीं धनुर्बाणौ बिभ्रत्यै नमः। ॐ श्रीं अक्षमालां दधानायै नमः। ॐ श्रीं चिन्मुद्रां बिभ्रत्यै नमः। ॐ श्रीं अष्टादशभुजायै नमः। ॐ श्रीं लक्ष्मी नमः। ॐ श्रीं महाष्टादशपीठगायै नमः। ॐ श्रीं भूमिनीलादिसंसेव्यायै नमः। ॐ श्रीं स्वामिचित्तानुवर्तिन्यै नमः। ॐ श्रीं पद्मायै नमः। ॐ श्रीं पद्मालयायै नमः। ॐ श्रीं पद्मिन्यै नमः। ॐ श्रीं पूर्णकुम्भाभिषेचितायै नमः। ॐ श्रीं इन्दिरायै नमः। ॐ श्रीं इन्दिराभाक्ष्यै नमः। ॐ श्रीं क्षीरसागरकन्यकायै नमः। ॐ श्रीं भार्गव्यै नमः। ॐ श्रीं स्वतस्त्रेच्छायै नमः। ॐ श्रीं वशीकृतजगत्पतये नमः। ॐ श्रीं मङ्गलानां मङ्गलाय नमः। ॐ श्री देवतानां देवतायै नमः। ॐ श्रीं उत्तमानामुत्तमायै नमः। ॐ श्रीं श्रेयसे नमः। ॐ श्रीं परमामृतायै नमः। ॐ श्रीं धनधान्याभिवृद्धये नमः। ॐ श्रीं सार्वभौमसुखोच्छ्रयायै नमः। ॐ श्रीं आन्दोलिकादिसौभाग्यायै नमः। ॐ श्रीं मत्तेभादिमहोदयायै नमः। ॐ श्रीं पुत्रपौत्राभिवृद्धये नमः। ॐ श्रीं विद्याभोगबलादिकायै नमः। ॐ श्रीं आयुरारोग्यसम्पत्तये नमः। ॐ श्रीं अष्टैश्वर्यायै नमः। ॐ श्रीं परमेशविभूतये नमः। ॐ श्रीं सूक्ष्मात् सूक्ष्मतरागतये नमः। ॐ श्रीं सदयापाङ्गसन्दत्तब्रह्मेन्द्रादिपदस्थितये नमः। ॐ श्रीं अव्याहतमहाभाग्यायै नमः। ॐ श्रीं अक्षोभ्यविक्रमायै नमः। ॐ श्रीं वेदानां समन्वयायै नमः। ॐ श्रीं वेदानामविरोधायै नमः। ॐ श्रीं निःश्रेयसपदप्राप्तिसाधनायै नमः। ॐ श्रीं निःश्रेयसपदप्राप्तिफलायै नमः। ॐ श्रीं श्रीमन्तराजराज्ञै नमः। ॐ श्रीं श्रीविद्यायै नमः। ॐ श्रीं क्षेमकारिण्यै नमः। ॐ श्रीं बीजजपसन्तुष्टायै नमः। ॐ श्रीं श्रीं बीजजपसन्तुष्टायै नमः। ॐ श्रीं ऐं ह्रीं श्रीं बीजपालिकायै नमः। ॐ श्रीं प्रपत्तिमार्गसुलभायै नमः। ॐ श्रीं विष्णुप्रथमकिङ्कर्यै नमः। ॐ श्रीं क्लीङ्कारार्थसावित्र्यै नमः। ॐ श्रीं सौमङ्गल्याधिदेवतायै नमः। ॐ श्रीं श्रीषोडशाक्षरीविद्यायै नमः। ॐ श्रीं श्रीयन्त्रपुरवासिन्यै नमः। ॐ श्रीं सर्वमङ्गलमाङ्गल्यायै नमः। ॐ श्रीं शिवायै नमः। ॐ श्रीं सर्वार्थसाधिकायै नमः। ॐ श्रीं शरण्यायै नमः। ॐ श्रीं त्र्यम्बकायै नमः। ॐ श्रीं गौर्यै नमः। ॐ श्रीं नारायण्यै नमः।